प्रह्लादप्रभुरस्ति चेतव हरिः सर्वत्र मे दर्शया स्तम्भे चैनमिते ब्रुवन्तमसुरं तत्राविरासे धरिः वक्षस्तस्य विदारय निजनखैर्वात्सल्यमावेदया आर्तात्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामात्रविभीषणोयमधुना त्वार्थो भयादागतः सुग्रीवानयपालयेह मधुना पौलस्त्यमेवागतं एवं यो भयमस्य सर्वविदितं लङ्काधिपत्यं ददा आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्यतकरं ब्रह्मेश देवेश मां पाहि ते प्रचुरार्तरावकरिणं देवेश शक्तिश मां मा चक्रश्रिया तत्क्षणा आर्तत्राणपरायण स भगवान् नारायणो मे गतिः हा कृष्णाच्युतः कृपा जलनिधे हा पाण्डवानां गते क्वासि क्वासि सुयोधनादवगतां हार क्षमां द्रौपदीम् इत्युक्तो यो रक्षदापद्गणात् आर्तत्राणपरायण स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरणं च पिबतां सन्तापसंहारकं पाषाणश्च यदङ्घ्रितो निजवधूरूपं मुनेराप्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यन्नाम परिमितं संसारवारान्निधिं त्यक्त्वा गच्छति दुर्जनोऽपि परमं विष्णोपदं शाश्वतं तन्नेवाद्भुतकारणं त्रिजगतां नाथस्य दासोऽस्म्यहम् आर्तत्राणपरायण स भगवान् नारायणो मे गतिः पित्रा भक्तोत्तमं यो ध्रुवं दृष्ट्वा तत्सममारुरुक्षमुचितं मात्रावमानं यो गतं योदात्तं शरणागतं तु तपसा हे मादृसिंहासनं आर्तत्राणपरायण स भगवान् नारायणो मे गतिः नाधीतश्रुतयो न ना तत्त्वमतयो घोषस्थिता गोपिका जारिण्यकुलजातिधर्मविमुखा अध्यात्मभावं ययुः भक्तिर्यस्य ददाति मुक्तिमतुलां य सद्गतिर्हार्तत्राणपरायण स भगवान् नारायणो मे गतिः क्षुतृष्णार्तसहस्रशिष्यसहितं दुर्वाससंक्षोभितं द्रौपद्याभयभक्तियुक्तमनसा शाकं स्वहस्तार्पितं भुक्त्वा पयतात्मवृत्तिमखिला आवेदयन् यः पुमान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः ये रघुत्तमेन जलधे स्थिरे दशास्यानुगा स्त्वाया तं रघुरामपालय विभो रक्षातुरं मामिति पौलस्येन सदसि भ्रात्राचलं कापुरे आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः येनावाहि महार्णवे सुमति संवर्तकाले महा लीलाक्रोडवपुर्दरेण हरिणा नारायणेन स्वयं यापि द्रुमसंप्रवृत्तिमचिरार्धत्वापयोगात् प्रियम् आर्तत्राणपरायण स भगवान् नारायणो मे गतिः योद्धासौ भुवनत्रये मधुमतिर् भर्ता बले राधाय अकरोद्रतेरतिमनः पूर्तिं सुरेन्द्रानुजः यो वा रक्षदधीनपाण्डुतनयान् नातेत्यभीतिं गतान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यस्सान्दीपनिदेशतश्च तनयं लोकान्तरत्सन्नतं चानीयप्रतिपाद्यपुत्रमरण दुजृम्भमाणार्तये सन्तोषं जनयन्न मेयमहिमा पुत्रार्धसम्पादनात् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यन्नामस्मरणादघौघसहितो विप्रपुराजामिलः प्राणोन्मुक्तिमवापतामनुदयः पापौ गदावर्तिमुकु सद्युभागवतोत्तमात्मनिनुतिं प्रापाम्भरीशाभिदा आर्तत्राणपरायणः स नारायणो मे गतिः यो रक्षद्वसनादिनित्यरहितं विप्रं कुचेलाभिदं दीनादीनचकोरपालनपरा श्रीशङ्खचक्रोज्ज्वलः तज्जीर्णाम्बरमुष्टिमात्रपृथुका नादाय भुक्त्वा क्षणात् आर्तत्राणपरायण स भगवान् नारायणो मे गतिः यत्कल्याणगुणाभिरामममलं मन्त्रोऽभिसंशिक्षते यः संतिवति प्रतिष्ठितमिदं विश्वं वदत्यागमः यो योगीन्द्रमनःसरोरुहतमः प्रध्वंसिचिद्भानुमान् आतत्राणपरायण स भगवान् नारायणो मे गतिः काळिन्दीहृदयाभिरामपुलिने पुण्ये जगन्मङ्गले चन्द्राम्भोजपटे वटे परिसरे भ्रात्रा समारोपिते श्रीरङ्गे भुजगेन्द्रभोगशयने शेते सदायं पुमान् आर्तत्राणपरायण स भगवान् नारायणो मे गतिः वात्सल्याधभयप्रधानसमया दात्तार्तिनिर्वापणात् औदार्यादघशोषणादगणिता श्रेयपदप्रापणात् सेव्य श्रीपतिरेव सर्वजगता मेते च षट्साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् ध्रुवः इति श्री आदिशङ्कराचार्यविरचिता नारायण अष्टादशश्लोकी सम्पूर्णम्